गायत्री छंद सूर्यनारायण देवता अर्चन नियोग सन्ध्या विद्रुम पद्मराग विलसद बन्धुक पुष्पारुण वन्द्यं कश्यपपुत्रं वरलसत् पद्मं प्रभं निर्मलतं देवासुरमोहिनी हृष्टचरण संसार बन्धच्छिदं भक्त्या नाथ विवाहयामि सकल त्रैलोक्यनाथ विष्णुजाय नमः सूर्यमावाहयामि उत्थाय च ध्यागच्छे विष्णुप्रतिष्ठानं गृहं नवान्नं मुक्तेश्वर महाविष्णु महेश्वरा ऋषय गायत्री विष्णु मनुष्य महाकाली महालक्ष्मी महासरस्वती दुर्गा देवी देवता अर्चन योग विद्युताम समप्रभां भगवती स्कन्दमुक्तिदाभीषणा कन्याभिकरवाळ खेटविलसत्खादिनां सेविता हस्ते चक्रगदा शिखेत विशिखाता तर्जनी विघ्नां मनोनात्मिकां श्री दुर्गां दुर्गाय नमो दुर्गे नवायामि उत्ताय विष्णु प्रतिष्ठानं गृहं सत्यनारायण देवतानां अस्मिन् मण्डले नवायामि उत्तागच्छत यागच्छत यतिष्ठत यस्निरोत्तम रांगितावाहन संस्थापन सन्निधानं सन्निरोधं श्रीकावुद्रस्तापुर दिनुदामुक्ति महामुद्रां गुरुमित्रनानि मनोज्योति जुषतां नादस्य बृहस्पतिर्यं पुनः सुमोदातु विष्णुवा स्वयमादयन्तां प्रतिष्ठनारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् गणनाथाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् व्याकराय विद्महे प्राकराय धीमहि तन्नो सूर्य प्रचोदयात् नारायणी विद्महे भगवती धीमहि तन्नो वदे गौरी प्रचोदयात् सत्यादि पंचदेवतानां सुप्रतिष्ठितां भवतां भवतां नमो नारायणाय नारायणाय आसनं नमो नारायणाय पदासनं नमः। ओम नमः शिवाय सदाशिवाय आसनं नमो नमः शिवाय सदाशिवाय पदासनं नमः। ओम गाङ्गेशाय आसनं नमो गाङ्गेशाय।